यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुर्कीर्तिं प्रदां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण पौरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवैनं देवताभिरुद्धरति यावती वै देवतास्ता सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवि दिवे नमस्कुर्यान्नाशीलं कीर्तये देता येव देवताः प्रीणाति पर्याप्त्य अनन्तरायाय सर्वस्तोमेति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य द्वितीयै ॐ शतमेनमेवा शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्नेयसत्विञ्जसते ममर्पयेन्द्रावतीमवचितिमिहावः अयं मूर्ता परमेष्टि सुवच्च समानान उत्तम श्लोको अस्तु शतमानं भवति अननि शतमानं भवति शतायुः पुरुष शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शिवं कर्मास्तु शास्त्र समृद्धिरस्तु वेद समृद्धिरस्तु धनधान्य समृद्धिरस्तु पाड़ी पंटा पशुफल सिद्धिरस्तु उन्नत उद्योगाभिवृद्धिरस्तु आयुरारोग्याभिवृद्धिरस्तु